ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु रक्ताद्यर्थकप्रकरणे भवामः। अस्य रक्ताद्यर्थकप्रकरणस्य अस्माकं क्रमे गतपाठः एकविंशः पाठः तत्र प्रवृत्तः। अस्मिन् एकविंशे पाठे तत्र क्रतूक्तात् सूत्रान्तात् ठक् इति सूत्रे सूत्रान्तेभ्यः शब्देभ्यः ठक् प्रत्ययः भवति। तदधीते तद्वेद इत्यस्मिन् अर्थे इति योऽयं विषयः विगतपाठे अवशिष्टः आसीत्। सः विषयः अस्माभिः चर्चितः। तत्र साङ्ग्रहसूत्रिकः, यौगसूत्रिकः इत्यादीनि उदाहरणानि दृष्टानि। अपि च वार्तिकं तत्र पठितं सूत्रान्तात् त्वकल्पादेरेवेक्ष्यते इति। नाम सूत्रान्तं यद्भवति तस्मात् तु तादृशमेव सूत्रान्तं प्रातिपदिकम् अथवा सुबन्तम् अत्र अपेक्षितं। यत् सूत्रान्तं कल्पादिः न भवति। अतः कृत्वा एव तत्र कल्पसूत्रशब्दात् ठक् न भवति, अपि तु अण् एव भवति। अतः काल्पसूत्रः इति एकम् उदाहरणं तत्र साधितं। ततः परं तत्र वार्तिकान्तरं पठितं विद्यालक्षणकल्पान्ता चेति वक्तव्यम् इति। नाम विद्या अन्ते भवति, लक्षण इति शब्दः अन्ते भवति, कल्प अन्ते भवति। यस्य शब्दस्य तदन्तात् शब्दादपि तत्र ठक् प्रत्ययः तदधीते तद्वेद इत्यस्मिन् अर्थे भवति। अतः वायसविद्यिकः, गौलक्षणिकः, आश्वलक्षणिकः, पाराशरकाल्पिकः इति च इमानि उदाहरणानि तत्र अस्माभिः साधितानि। तत्र विद्याशब्दविषये कश्चन निषेधः उक्तः। नाम अङ्गक्षत्रधर्मत्रिपूर्वात् विद्यान्तान्नेति वक्तव्यं। नाम विद्यान्तः शब्दः अपेक्षितः, परन्तु कीदृशः? यस्य पूर्वपदं तत्र अङ्ग इति न स्यात्, क्षत्र इति न स्यात्, धर्म इति न स्यात्, त्रि इति च न स्यात्। अतः तत्र तु अणेव भवति। अतः तत्र आङ्गविद्याः, क्षात्रविद्याः, धार्मविद्याः, त्रिविधा विद्या, त्रिविद्या ताम् अधीते वेदवा त्रैविद्यः इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः परं तत्र वार्तिकान्तरं पठितम् आख्यानाख्यायिकेतिहासपुराणेभ्यश्च इति। तत्र आख्यानवाचिभ्यः शब्देभ्यः, आख्यायिकावाचिभ्यः शब्देभ्यः, इतिहास इति शब्दात्, पुराण इति शब्दात् च तत्र अस्माभिः तदधीते तद्वेद इत्यस्मिन् अर्थे तत्र प्रत्ययः पठितः, ठक् प्रत्ययः पठितः। अतः तत्र क्रमशः उदाहरणानि यवक्रीतम् अधिकृत्य कृतम् आख्यानम् उपचारात् यवक्रीतं तदधीते वेत्ति वा यावक्रीतिकः इति। ततः परं वासवदत्ताम् अधिकृत्य कृता आख्यायिका वासवदत्ता ताम् अधीते वेत्ति वा इति वासवदत्तिकः इति रूपं साधितं। वासवदत्तिकः इत्यत्र एव तत्र लुवाख्यायिकाभ्यो बहुलम् इत्यनेन वार्तिकेन तत्र अधिकृत्य कृते ग्रन्थे इत्यस्मिन् अर्थे वृद्धाच्छः इत्यनेन छ प्रत्ययः विधीयते, तस्य प्रत्ययस्य लुप् भवति। अतः वासवदत्ता इति शब्दात् वासवदत्तिकः इति प्रयोगः सिद्धः भवति। एवमेव इतिहासशब्दात् ठकि सति ऐतिहासिकः तदधीते तद्वेद इत्यस्मिन् अर्थे, पुराणशब्दात् ठकि सति पौराणिकः इति शब्दः तदधीते तद्वेद इत्यस्मिन् अर्थे अस्माभिः तत्र साधितः। ततश्च सर्वादेः सादेश्च लुग् वक्तव्यः इति वार्तिकान्तरम् अस्माभिः तत्र पठितं। तत्र च तस्य अर्थः दृष्टः। नाम सर्वादिः यः शब्दः वर्तते, सादिश्च यः शब्दः वर्तते, तस्मात् तदधीते तद्वेद इत्यस्मिन् अर्थे यः कोऽपि प्रत्ययः उक्तः भवतु नाम तस्य प्रत्ययस्य लुगेव भवति। अतः सर्वतन्त्रम् अधीते इति सर्वतन्त्रः
अस्मिन् अर्थे अण् प्रत्ययः भवति, तस्य अणः लुक् भवति इति। सर्ववार्तिकम् अधीते इति क्षन्तव्यः। वार्तिकेन सह अधीते इति क्षन्तव्यः। तानि रूपाणि इदानीम् अग्रे पठनीयानि अस्ति। गतपाठे अस्माभिः अस्य वार्तिकस्य एकमेव उदाहरणं साधितं। किं? सर्ववेदान् अधीते सर्ववेदः, तावदेव। तर्हि सर्वे च इमे वेदाश्च सर्ववेदाः तान् अधीते सर्ववेद। तर्हि सर्ववेदशब्दात् प्रकृते तदधीते तद्वेद इत्यस्मिन् अर्थे अणप्रत्ययः भवति। तस्य अणप्रत्ययस्य सर्वादेश्च सर्वादेः सादेश्च लुक् वक्तव्यः इत्यनेन वार्तिकेन लुक् भवति। अतः तत्र सर्वदेवः क्षन्तव्यः सर्ववेदः, यः सर्वान् वेदान् पठति अथवा सर्वं वेदं यः पठति सः सर्ववेदः एव भवति। अपि च गते पाठे पाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थं पठिता, सर्ववेद इति अणोलुकि आदिवृद्ध्यभावः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। एवञ्च अयम् आसीत् तत्र एकविंशः पाठः रक्ताद्यर्थकप्रकरणस्य। तदधुना द्वाविंशः पाठः अस्य रक्ताद्यर्थकप्रकरणस्य भवति आरब्धः। अतः तस्मिन् पाठे नाम अस्मिन् द्वाविंशे पाठे वयं तत्रादौ यद्वार्तिकम् अस्माभिः गतपाठे आरब्धम् आसीत् तस्य वार्तिकस्य अवशिष्टः भागः अत्र चर्च्यते। समीचीनं भवतु। तर्हि तत्र उच्यते अग्रे सर्वतन्त्र इति। तस्य उच्यते विग्रहं कथयति व्याख्याता। पश्यन्तु, सर्वतन्त्राणि अधीते, सर्वाणि च इमानि तन्त्राणि च सर्वतन्त्राणि तानि अधीते वेदवा इति इत्यस्मिन् अर्थे तत्र सर्वतन्त्र इत्यस्मात् सुबन्तात् तत्र अणप्रत्ययः भवति। अतः तस्मात् नाम तस्य अणः तस्सः कस्मिन् अर्थे तदधीते तद्वेद इत्यस्मिन् अर्थे भवति। अतः तस्य अणः लुग् भवति। सर्वतन्त्रः इत्येव लभ्यते। अतः लोकेऽपि प्रयोगः श्रुतः स्यात् भवति। एते तु सर्वतन्त्राः सन्ति, अर्थात् सर्वान् तन्त्रान् जानन्ति इत्यर्थः। क्षन्तव्यः, सर्वाणि तन्त्राणि जानन्ति इत्यर्थः। तन्त्रशब्दः नपुंसकलिङ्गे। सर्वाणि तन्त्राणि जानन्ति इत्यर्थः। कस्य? सर्वतन्त्र इति शब्दस्य। नाम तत्र तदधीते तद्वेद इत्यस्मिन् अर्थे अपि सर्वतन्त्रः इत्येव प्रयोगः भवति इत्यर्थः। एवं खलु? अथवा सर्वतन्त्राणि अधीते। विग्रहस्तु एवमेव दर्शनीयः, सर्वतन्त्राणि अधीते। अस्तु, सर्वं तन्त्रम् अधीते इति एकवचनत्वेन अपि शक्यते, क्लेशो नास्ति। सर्वशब्दः एकवचने अपि वर्तते। स च एकवचने विद्यमानस्य तन्त्रशब्दस्य एकवचनेत्वेनापि एकवचनान्तविशेषणत्वेनापि प्रयोक्तुं शक्यते। भवतु। अग्रे प्रयोगः अस्ति सवार्तिक इति। तत्र कथं विग्रहः? व्याख्याता कथयति वार्तिकेन सह सवार्तिकम् इति। एवं खलु? तेन सवार्तिकेन बहुव्रीहिः वर्तते। कुतः? न, बहुव्रीहिः तु अस्ति, परन्तु केन? तेन सहेति तुल्ययोगे। एवं खलु? पुत्रेण सह सपुत्रः इति यथा बहुव्रीहौ पठितं खलु, तेन सहेति तुल्ययोगे इति, तद्वदत्रापि। अतः तत्र कथयति अग्रे, समारयति, पठितां व्यवस्थां समारयति। वोपसर्जनस्य इति सभावः, नाम सः इत्यस्य स्थाने वोपसर्जनस्य इत्यनेन सूत्रेण सभावः भवति इति। नाम स इति आदेशो भवति इत्यर्थः। अतः सवार्तिक इति शब्दः लभ्यते। वार्तिकेन सह सवार्तिकं। कः अर्थः अग्रे? सवार्तिकं सूत्रम् अधीते इत्यर्थः। तर्हि प्रयोगः कः? सवार्तिकः। नाम सवार्तिकम् अधीते वेत्ति वा। सवार्तिकं किमस्ति? सूत्रं वर्तते। परन्तु सवार्तिकं कः पठन्नस्ति? नाम यः
यः अधीयानः वर्तते, यः पठन् वर्तते, यः अध्ययनं वार्तिकानां कुर्वन्नस्ति अथवा यः वार्तिकानि जानाति, सः सवार्तिकः। अतः अस्मिन् समये वयमपि सवार्तिकाः स्मः। कुतः? यतः सर्वादेः सादेश्च इति लुग्वक्तव्यः इति सूत्रेण एव अस्माभिः क्षन्तव्य इति वार्तिकेन एव अस्माभिः सवार्तिकः इति प्रयोगः साध्यमानः वर्तते। अतः वयम् अध्येतारः अपि सवार्तिकाः स्मः। यतः वार्तिकसहितान् सूत्रान् वयं वार्तिकसहितानि सूत्राणि वयं पठन्तः स्मः इत्यर्थः। समीचीनम्। इदानीम् एकः प्रयोगः अग्रे वर्तते, तद्विषये कथयति किं? द्विगोरिति, नाम द्विगोर्लुग्, द्विगोर्लुगनपत्ये इति खलु सूत्रं पठितं पूर्वम् अस्माभिः अपत्याधिकारप्रकरणे। इति लुक् नाम एतेन लुक्, परन्तु क्व तत् कथयति? द्वे तन्त्रे अधीते वेत्ति वा इत्यर्थे। यः तन्त्रद्वयं पठति अथवा तन्त्रद्वयं जानाति इत्यस्मिन् अर्थे तद्धितार्थे द्विगुनिमित्तत्वात् अणो लुकि। अत्र तद्धितार्थः तद्धितार्थे द्विगुनिमित्तत्वात्, प्रकृते तद्धितार्थे विवक्षिते द्विगुः अत्र उच्यमानः वर्तते। तद्धितार्थे यः द्विगुः भवति तद्द्विगुनिमित्तत्वम् अस्य अणः वर्तते। तद्द्विगुसमासनिमित्तत्वम् अस्य अणः वर्तते। अतः तादृशस्य अणः प्रकृते एतेन केन? द्विगोर्लुग्नपत्ये इत्यनेन लुग् भवति इत्यर्थः। सम्यक्। अतः कथयति? आदिवृद्ध्यभावे द्वितन्त्र इति रूपं, तर्हि अण एव न स्थितः, तर्हि आदिवृद्धिरपि कुतः? अतः द्वितन्त्र इति रूपं भवति इत्यर्थः। सम्यक्। एवञ्च अयञ्च यः प्रयोगः साधितः कः? द्वितन्त्रः इति। प्रकृतप्रयोगस्य सम्बन्धः तत्र सर्वादेः सादेश्च लुक् इत्यनेन सह नास्ति। एवं खलु? इदं पृथक्तया उदाहरणमेकम् अत्र प्रदत्तं वर्तते। नाम अत्र द्विगोर्लुग्नपत्ये इत्यनेन लुग् भवति इति तावदेव। एवं किल इति एकम् उदाहरणमत्र प्रदत्तम्। इदानीम् अग्रे अत्र वार्तिकम् अस्ति। तद्वार्तिकम् अस्माभिः पठनीयम्। वार्तिकद्वयस्य एकवाक्यत्वेनैव पाठः कृतः वर्तते। तच्च वार्तिकम् इत्थम्। इकन्पदोत्तरपदाच्छतषष्ठे क्षन्तव्यः इकन्पदोत्तरपदाच्छतषष्ठे श्रिकन्पथः इति। तत्र वार्तिकस्य अर्थः ज्ञातव्यः। किमुच्यते? इकन्पदोत्तरपदात्, इकन् इति एकं पदं, पदच्छेदं यदि भवन्तः पश्यन्ति तत्र इकन् इति एकं प्रथमं पदं वर्तते। पदोत्तरपदात् इति द्वितीयं पदं वर्तते। पदोत्तरपदात् इत्यत्र पञ्चमी विभक्तेः एकवचनम् अस्ति। पदम् उत्तरपदं यस्मात् अथवा प अ द अ पद इति आनुपूर्वी पूर्वकं यत् सुबन्तम् अथवा यः शब्दः, पद इत्याख्यः यः शब्दः, सः यदि उत्तरपदत्वेन भवति, पदोत्तरपदात् इकन् इति अन्वयः। नाम पदोत्तरपदः यः शब्दः अथवा पदोत्तरपदं यत् सुबन्तं, तस्मात् इकन् इति प्रत्ययः भवति। एवं खलु? इति नाम वार्तिकद्वयस्य एकमेव वार्तिकं कृतं यद्वर्तते तत्र प्रथमस्य वार्तिकस्य अयम् अर्थः। व्याख्यातारमपि पश्यन्तु। इकन् पदोत्तरपदात् कथयति? पदशब्दः उत्तरपदं यस्य सः पदोत्तरपदः। नाम पद इति शब्दः यस्य उत्तरपदं वर्तते तस्य पदोत्तरपदत्वं भवति। नाम तत् पदोत्तरपदः सः पदोत्तरपदः भवति। तर्हि तादृशात् तद् उदाहरणे इतोपि स्फुटीभविष्यति। तत्र उच्यते तस्मात् उक्ते अर्थे, कः अर्थः उक्तः? तदधीते तद्वेद इति उक्ते अर्थे इकन् वक्तव्यः इति। इकन् तत्र वक्तव्यः।
इति एकस्य नाम वार्तिकस्य अर्धभागस्य अयम् अर्थः। वार्तिकस्य अपरं भागं पश्यन्तु किमुक्तं मूले शतषष्टेः शिकन्पथः इति। अर्थात् शतषष्टेः तत्र शतशब्दात् षष्ठिशब्दात् च परतः यः पथिन् शब्दः, शतषष्टेः तत्र पञ्चमी विभक्तेः एकवचनं वर्तते। शिकन् इति प्रथमान्तं, पथः पथः इति तत्र पञ्चमी विभक्तेः एकवचनं। कोऽर्थः पश्यन्तु, शतशब्दात् व्याख्यातारं पश्यन्तु, शतशब्दात् षष्ठिशब्दात् च परः यः पथिन् शब्दः, नाम शत इत्यस्मात् परतः पथिन् शब्दः यदि भवति, अथवा षष्ठी इति शब्दात् परतः यदि पथिन् शब्दः भवति, तर्हि तादृशात् शब्दात् उक्ते अर्थे, कस्मिन् उक्ते अर्थे, कः अर्थः उक्तः, तदधीते तद्वेद इति उक्ते अर्थे शिकन् प्रत्ययः वक्तव्यः, नाम शिकन् इति प्रत्ययो भवति इत्यर्थः। सम्यक् एवं खलु। ततः उदाहरणानि क्रमशः दीयन्ते। तर्हि प्रथमवार्तिकस्य यद् उदाहरणम् अस्ति, किं पदोत्तरपदात् इकन् भवति, तस्य उदाहरणं दीयते। नाम प्रथमवार्तिकस्य यः अर्थः अस्माभिः ज्ञातः, तादृशात् शब्दात् तदधीते तद्वेद इत्यस्मात् अग्रे उदाह्रियते किं पूर्वपदिक इति। मूले पश्यन्तु, पूर्वपदिकः किमुच्यते, पूर्वपदम् अधीते वेत्ति वा इत्यर्थः। तर्हि पूर्वपदशब्दं वयं पश्यन्तः स्मः। अयं शब्दः पदोत्तरपदशब्दः वर्तते, अथवा पदोत्तरपदम् इदं पदं वर्तते, किं पूर्वपदिक इति। एवं खलु। अतः पूर्वपद इत्यस्मात् शब्दात् ठक् प्रत्ययः आदिवृद्धिः, ठस्य इकादेशः, पौर्वपद इक पौर्वपदिक सुप्रत्ययः सस्यऋत्विसर्गे सति पौर्वपदिकः इति रूपं सिद्धम्। अग्रे एवम् उत्तरपदिकः इति। परन्तु पूर्वपदशब्दात् तदधीते तद्वेद इत्यस्मिन् अर्थे ठक् न भोः, शिकन् प्रत्ययः। अहं भ्रान्तः, परन्तु गृहीतं यदा आदिवृद्धेः अभावः यदा दृष्टः, पूर्वपदिकः उत्तरपदिकः, तदा बुद्धिः आगता, आम् अत्र ठक् नास्ति, अत्र तु शिकन् प्रत्ययः मया स्वयं पठितः सूत्रार्थकरणसमये, अतः अवधानं न कृतम्। अस्तु, तर्हि पूर्वपदशब्दात् शिकन् प्रत्ययः, शिकन् षित्, तस्य किम् अवशिष्यते, इका इत्येव अवशिष्यते। षकारस्य इति संज्ञा, नकारस्यापि इति संज्ञा, शिका इति अवशिष्यते। अयं ञित् णित् कित् वा नास्ति इति कृत्वा आदिवृद्धेः प्रसङ्गः एव नास्ति, अतः पूर्वपदिका इति। एवम् उत्तरपदिक इति पश्यन्तु उपरि, उत्तरपदिकः उत्तरपदम् अधीते वेत्ति वा यः सः उत्तरपदिकः इति। प्रकृते उत्तरपदशब्दात् शिकन् प्रत्ययः उत्तरपदिकः इति रूपं सिद्धं भवति। सम्यक्। ततः परम् इदानीं वार्तिकस्य उत्तरार्धे किमुक्तं पश्यन्तु उपरि, शतषष्टेः शिकन् पथः, नाम तादृशः शब्दः यः शब्दः तत्र पथिन् शब्दान्तः भवति, परन्तु तस्मात् पूर्वं शतशब्दः भवेत् अथवा षष्ठिशब्दः भवेत् इत्यर्थः। तस्मादपि तत्र आम्, तस्मात् शतषष्ठे शिकन् पथः, तस्मादपि शिकन् प्रत्ययः भवति। एवं खलु, तत्पूर्वमुक्तमेव। शतशब्दात् षष्ठिशब्दात् च परः यः पथिन् शब्दः, तस्मात् उक्ते अर्थे शिकन् प्रत्ययः भवति। नाम एतेन नाम आहत्य वार्तिकेन शिकन् प्रत्ययः एव उच्यते, परन्तु निमित्तानि भिन्नानि भिन्नानि वर्तन्ते। एवं किल। पदोत्तरपदादपि शिकन्, शतादेः षष्ट्यादेः
पथिन् शब्दादपि किं शिकन् प्रत्ययः एव इत्यर्थः। सम्यक्। अधिका स्पष्टता उदाहरणे भविष्यति। किं तत्र उच्यते, किम् उदाहरणं किं साधनीयं, शतपथिकः इति। तर्हि तत्र शतपथं नाम वाजसनेयी ब्राह्मणम् इति। वाजसनेयी ब्राह्मणग्रन्थः कश्चन वर्तते, तस्य नाम वर्तते किं, शतपथं। तदधीते वेत्ति वे इत्यर्थः। नाम तद् अधीते, यः तद् अधीते तद् जानाति च एव। तदधीते तद्वेत्ति इत्यस्मिन् अर्थे तत्र शिकन् प्रत्ययः भवति। तर्हि शतपथिन् शिकन्, शिकन् इत्यस्य इक इति अवशिष्यते, टिलोपः भवति। केन? नान्तस्य पदस्य टेर् लोपः स्यात् तद्धिते परे पथिन् इति नान्तम्, अतः तत्र इन् इति लुप्यते। शतपथ् इक, शतपथिक सुप्रत्ययः सस्यरुत्तविसर्गे सति शतपथिकः इति रूपं सिद्ध्यति। सम्यक्। ततः अग्रे कथयति, शतपथिक व्याख्याता कथयति, शतपथं नाम वाजसे, अस्तु एतदुक्तमेव अग्रे। शतपथिकी इति स्त्रीलिङ्गे उदाहरति। किं? टित्वाग्निमिति भावः। व्याख्याता तु कथयति, शिकन् इति पाठानुरोधेन शित्वात् इति युक्तं स्यात् इति एषः कथयति। तर्हि शिकन् इति यः वर्तते सः तु टित् नास्ति खलु। सम्यक्। यदि भवतां पुस्तके तत्र पाठः एवं वर्तते मूले, टित्वाग्निः इति भावः, तर्हि सः पाठः न युज्यते। कुतः? शिकन् इति प्रत्ययः टित् नास्ति, सः तु नित् अस्ति। एवं खलु। शिकन् इति तु टित् नास्ति, सः तु नित् अस्ति, परन्तु षित् अस्ति इति कृत्वा षिद्गौरादिभ्यश्चित्तेन ङीष् खलु भवति। अतः टित्वात् ङीप् इति प्रसङ्गः अत्र नास्ति, दोषः एषः मूले। अतः मम सविधे तत्र सम्पादकेन अयं दोषः परिष्कृतः वर्तते। भवतां सविधे विद्यमाने पाठे यदि नाम षित्वात् ङीष् इति भावः इति यदि अस्ति तर्हि सः पाठः शुद्धः। टित्वात् ङीप् इति भावः इति यदि पाठः तर्हि सः पाठः तु अशुद्धः इत्येव तत्र चिन्तनीयम्। एवं खलु। अतः तत्र उक्तम् एवं षष्ठिपथिकः षष्ठिपथिकी नाम तद् षष्ठिपथिकी इति रूपं भवति इत्यर्थः। एवं पूर्वपदिकः पूर्वपदिकी, उत्तरपदिकः उत्तरपदिकी, तत्रापि एषा व्यवस्था एवं रीत्या ज्ञातव्या। सम्यक्। एवञ्च प्रकृतवार्तिके एतावान् विशेषः अत्र भवति, यश्च अस्माभिः अधुना पठितः। इदानीं तत्र अग्रे अस्माभिः सूत्रम् आरब्धव्यं वर्तते। वार्तिकस्थः तु विषयः सम्पन्नः, अपि च ठकः विषयः अपि सम्पन्नप्रायः। इदानीं तदेव तदधीते तद्वेद इत्यस्मिन्नेव अर्थे केचन अन्येपि अपवादप्रत्ययाः तत्र विहिताः वर्तन्ते। अतः तदर्थं तानि सूत्राणि अग्रे अस्माभिः पठ्यन्ते। तेषु सूत्रेषु अग्रिमं भवति क्रमादिभ्यो वुन् इति। तत्र क्रमादिभ्यः इति एकं पदं वर्तते, पञ्चमीविभक्तेः एकवचनान्तं पदं वर्तते। वुन् इति प्रथमान्तं वर्तते, नाम प्रथमाविभक्तेः एकवचनान्तं वर्तते इत्यर्थः। समीचीनं। क्रम आदौ येषां ते क्रमादयः इत्युच्यते। समीचीनं। केचन शब्दाः, कश्चन गणः कृतः, तस्मिन् गणे केचन शब्दाः पठिताः। तर्हि कः सूत्रार्थः?
व्याख्याता कथयति तदधीते तद्वेद इत्यर्थे इति शेषः। नाम तदधीते तद्वेद इत्यस्मिन् अर्थे क्रमादिभ्यो वुन् इत्यनेन सूत्रेण वुन् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। एवं तर्हि के क्रमादिगणे भवन्ति शब्दाः इति चेत् तत्र गणपाठः यद्यपि अत्र मूले एव अपि पठिष्यते, परन्तु सद्यः वयम् एकवारं पठामः। क्रम, पद, शिक्षा, मीमांसा, सामन्, एते केचन शब्दाः वर्तन्ते, ये शब्दाः क्रमादिगणे पठिताः वर्तन्ते इत्यर्थः। भवतु। तत्र व्याख्याता किं कथयन्नस्ति तत् पश्यामः। उदाहरणे क्रमक इति कथं विग्रहः? क्रमम् अधीते वेत्ति वा इति क्रमकः इति। वैदिकमन्त्राणां कश्चन व्यवस्थाविशेषः क्रमः इत्युच्यते। अतः तत्र तदेव क्रमम् अधीते वेत्ति वा इत्यस्मिन् अर्थे तत्र अणप्रत्ययः क्षन्तव्यः प्रकृतसूत्रेण। केन सूत्रेण? क्रमादिभ्यो वुन् इत्यनेन सूत्रेण वुन् प्रत्ययः भवति। क्रम वुन्, वुनः वु अवशिष्यते। क्रम वु, वु स्थाने अकादेशः केन? तत्र अस्माकं युवोरनाकौ इत्यनेन सूत्रेण क्रम अक इत्यवस्थायां मकारोत्तरवर्तीयः अकारः तस्य अकारस्य यस्येति इत्यनेन लोपः क्रियते। क्रम अक क्रमक सुप्रत्ययः सस्य रुत्वे विसर्गे सति क्रमकः इति रूपं सिद्धं भवति। सम्यक्। इति ततः परम् अन्यानि अपि तत्र रूपाणि द्रष्टव्यानि किल। कथयति व्याख्याता कथयति अयं क्रमादिगणः इत्यर्थः। अग्रे कथयति नाम किमुक्तवान्? क्रमादिगणं पठति इति। क्रमादिगणः मूले एव पठितः। क्रम, पद, शिक्षा, मीमांसा, क्वचित् अन्यत्र गणपाठे सामन् इत्यपि दृश्यते। सम्यक्। अतः तत्र कथयति पदकः, शिक्षकः, मीमांसकः इत्यादीनि उदाहरणानि। अर्थात् पदम् अधीते वेत्ति वा यः सः कः? पदकः। शिक्षा, शिक्षाम् अधीते वेत्ति वा सः कः? शिक्षकः इति। यतः वुन् इति प्रत्ययः वर्तते, तस्य अक इति अवशिष्यते। एवमेव मीमांसाम् अधीते वेत्ति वा मीमांसकः इति अर्थः तत्र सिद्धः भवति। सम्यक्। आम्। तर्हि एतद् वार्तिकगतः अयम् एतावान् विशेषः भवति। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं तत्र एवं भवति। अनुब्राह्मणादिनिः इति। तस्य सूत्रस्य पदच्छेदः तत्र द्रष्टव्यः। अनुब्राह्मणात् इति। अनुब्राह्मण इति शब्दस्य पञ्चमी विभक्तेः एकवचनम् अस्ति। अनुब्राह्मणात् इति। इनिः, इनिः इति पञ्चमी विभक्तिः या वर्तते तस्याः पञ्चम्याः विभक्तेः एकवचनम् अस्ति। सम्यक्। तर्हि अनुब्राह्मणात् इति शब्दात् इनि प्रत्ययः भवति। कस्मिन् अर्थे? तदधीते तद्वेद इत्यस्मिन् अर्थे। व्याख्याता कथयन्नस्ति तत्र शेषपूर्णेन सूत्रं व्याचष्टे तदधीते तद्वेद इति। तत्र सूत्रमुक्तं खलु तदधीते तद्वेद इत्यस्मिन् अर्थे। नाम तत्र मूले एव उक्तं खलु, मूले स्मारितम्, अर्थः स्मारितः तदधीते तद्वेद इति अर्थे। नाम अस्मिन् अर्थे इत्यर्थः। समीचीनं। तर्हि कः नाम उदाहरणं किं साधयिष्यते? अनुब्राह्मणानि इत्येव खलु उदाहरणं साधनीयम्। अतः तत्र उच्यते, नाम व्युत्पत्तिप्रकारः उच्यते।
आदौ ततः पूर्वं व्याख्याता कथयन्नस्ति इनि प्रत्यये नकारात् इकारः उच्चारणार्थः नाम तत्र नकारात् परतः यः इकारः वर्तते तस्य प्रयोजनं नास्ति तस्य प्रयोजनं केवलम् उच्चारणम् एव वर्तते अन्यत् किमपि शास्त्रीयं तेन न विधीयते अतः उपदेशे अज अनुनासिके इत्यनेन सूत्रेण नैव इतसंज्ञायाः अपि प्रसङ्गः नास्ति सः उच्चारणार्थः केवलः उच्चारणा एव स्वीकृतः अन्यथा तस्य स्वीकारः अथवा अस्तित्वम् एव नास्ति इत्यर्थः सम्यक् अग्रे कथयति तथा च उपदेश अन्त्यत्वाभावात् न इति संज्ञा इति भावः इति एवं खलु नाम इनि इत्यस्मिन् तु अन्त्यः कः अस्ति इकारः अस्ति भवतु नाम उच्चारणसामर्थ्याय वा स्यात् नाम परन्तु अस्ति तु अन्त्यः एव खलु न वा तर्हि कथयति नकारस्योपदेशे नाम इनि इत्यत्र नकारः यः अस्ति सः उपदेशस्थः नकारः अस्ति उपदेशे अन्त्यत्वाभावात् न इति संज्ञा नाम तस्य अन्त्यत्वं नास्ति अन्ते नकारः न तिष्ठति एवं खलु तत्र कश्चन वर्तते कः इकारः वर्तते इकारोच्चारणसामर्थ्यात् इनि इत्यस्य नकारस्य लोपः न भवति इत्यर्थः समीचीनं ननु अत इनिठनौ इति मत्वर्थेन इनैव सिद्धत्वात् इदं व्यर्थम् इत्यत आह एवं खलु एवं किल अत इनिठनौ इत्यनेन नाम अनुब्राह्मण इत्यस्मात् शब्दात् अत इनिठनौ इत्यनेन सूत्रेण एव तत्र इनि प्रत्ययः भवितुम् अर्हति तेनैव सिद्धिः भवितुम् अर्हति इति चेत् किमर्थं तत्र इदं सूत्रम् आरब्धव्यं तस्य तु नाम अस्याः पङ्क्तेः समन्वयनं तु पश्चात् कुर्मः परन्तु मूले यद् उदाहरणं दत्तं तदस्माभिः साधितं वा पश्यन्तु मूले किमुक्तं ब्राह्मणसदृशः ग्रन्थः ब्राह्मणेन सदृशः यः ग्रन्थः सः अनुब्राह्मणम् इत्युच्यते नपुंसकत्वं लोकात् अथवा कोशात् अग्रे कथयति तदधीते अनुब्राह्मणी नाम तादृशम् अनुब्राह्मणग्रन्थं या अधीते सा अनुब्राह्मणी भवति इत्यर्थः सम्यक् इति तत्र अयमपि विशिष्टम् उदाहरणम् अस्माभिः अत्र दृष्टम् अन्यथा तदेव अनुब्राह्मणी इति कथं भवति नाम तत्र इति शब्दः ब्राह्मणी इति शब्दः तु स्त्रीलिङ्गे खलु श्रूयते अनुब्राह्मणी इति पुल्लिङ्गे कथं रूपम् इति चेत् पुल्लिङ्गे अपि भवति इनि प्रत्ययान्ततया इत्यर्थः सम्यक् इदानीं ततः अग्रे पठनीयं कुतः ननु अत इनिठनौ अग्रिमः विचारः उच्यते नाम ननु अत इनिठनौ इति मत्वर्थे इनिनैव सिद्धत्वात् इदं व्यर्थं नाम मत्वर्थे नाम मत्वर्थे अपि तत्र इनि प्रत्ययः विधीयते खलु वा न वा अनुब्राह्मणी इति रूपं साधनीयम् एवं किल तर्हि तेन एव अत्र सिद्धिः भवितुम् अर्हति खलु परन्तु तत्र अर्थभेदः अस्ति वा इति यतः प्रकृते तु अनुब्राह्मणी इति रूपं कस्मिन् अर्थे साधितम् अनुब्राह्मणम् अधीते वेत्ति वा अनुब्राह्मणी इति इनि प्रत्ययान्ततया मत्वर्थकः इनिः यदि कृतः तर्हि अयमर्थः किं तत्र लप्स्यते वा इति चेत् लभ्यते नाम अनुब्राह्मणम् अधीते वेत्ति वा नाम अनुब्राह्मणं जानाति अथवा अनुब्राह्मणम् अस्य अस्ति नाम ज्ञानद्वारा अस्य अनुब्राह्मणं सम्पन्नम् अस्ति इति एतादृशम् अर्थं तत्र पुरस्कृत्य अत इनिठनौ इत्यनेन मत्वर्थे यः इनिः विधीयते तेन एव प्रकृतेपि इनि इति प्रत्ययः भवितुम् अर्हति खलु किमर्थम् अनुब्राह्मणादिनि इति सूत्रस्य आरम्भः कर्तव्यः अतः तत्र कथयति किम् अणबाधनार्थमिति मूले पश्यन्तु मत्वर्थीयेन एव सिद्धे अणबाधनार्थमिदम् इति
नाम मत्वर्थीये यः तत्र प्रयोगः विहितः वर्तते, नाम यः प्रत्ययः तत्र विधीयते, कः अयमेव इनि खलु विधीयते मत्वर्थीये मत्वर्थे केन अत इनिठनो इति। तर्हि तेनैव सिद्धे अत्र पुनः इनिर्विधानं कुतः इति चेत् अणबाधनार्थं मत्वर्थीयम् इनि प्रत्ययं प्रबाध्य अणप्रवर्तते। कुतः? प्रकृते प्राग्दीव्यतोण् इति अधिकारवशात्। अतः प्रकृते अणनापेक्षितः तस्य अणः बाधः भवतु एतदर्थं प्रकृते इनि प्रत्ययस्य आरम्भः कृतः वर्तते, अथवा इनि प्रत्ययस्य विधानार्थम् एतत् सूत्रम् अनुब्राह्मणादिनिः इति पठितं वर्तते इत्यर्थः। सम्यक् तदैव उक्तम्। अणबाधनार्थम् इदं भवति। तत्र अग्रे उक्तं भाष्ये तु प्रत्याख्यातमेव इदं, नाम एतत् सूत्रं भाष्ये तु सुतरां प्रत्याख्यातं, नाम अनुब्राह्मणी इत्यस्य रूपस्य सिद्धिः भाष्ये प्रकारान्तरेणापि तत्र दर्शिता वर्तते। अतः अनुब्राह्मणी इति शब्दस्य साधनाय केवलात् एकस्मात् अनुब्राह्मण इत्यस्मात् शब्दात् इनि प्रत्ययार्थं तत्र अनुब्राह्मणादिनिः इति सूत्रं न कर्तव्यम् इति भाष्यकारेण तत्र सिद्धान्तः उक्तः वर्तते। इतोपि विशिष्टः प्रत्याख्यानप्रकारः कः आश्रितः? प्रत्याख्यानं कर्तुं का युक्तिः? नाम अनुब्राह्मणी इति शब्दस्य साधनाय का युक्तिः आश्रिता तत्र, अथवा अयं प्रयोगः भवति अपि वा न वा इति तत्र किम् उक्तं तदर्थं तु अस्माभिः भाष्यम् एव एकवारम् उद्घाट्य द्रष्टव्यम् इत्यर्थः। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः भवति अनुब्राह्मणादिनिः इत्यत्र। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं सूत्रं भवति एवं। कथम्? वसन्तादिभ्यष्ठक् एवं खलु? तदेव खलु मूलसूत्रं? सत्यं। वसन्तादिभ्यष्ठक् अनुब्राह्मणादिनिः इति सूत्रसमनन्तरमेव इदं सूत्रं भवति। सम्यक् भवतु। तर्हि तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। वसन्तादिभ्यः पञ्चमी विभक्तेः बहुवचनं ठक् इति प्रथमान्तं। वसन्त आदौ येषां शब्दानां ते शब्दाः वसन्तादयः तेभ्यः वसन्तादिभ्यः इति तत्र विग्रहः ज्ञातव्यः। तदधीते तद्वेद इति अनुवर्तते, एवं किल? ततश्च तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययाः परश्च इति एतदपि सर्वम् अत्र अनुवृत्त्या लभ्यते। सम्यक्। ततः तत्र के शब्दाः पठिताः वसन्तादिगणे इति वयं द्रक्ष्यामः आदौ। तत्र वसन्त, ग्रीष्म, वर्षा, शरद्, हेमन्त, शिशिर, एवं खलु? वसन्त, ग्रीष्म, वर्षा, शरद, हेमन्त, शिशिर सर्वेपि षड् ऋतवः पठिताः। ततः अन्येपि शब्दाः केचन सन्ति। के? प्रथम, गुण, चरम, अनुगुण, अर्थवन्, आथर्वण इति एवं रीत्या 12 शब्दाः प्रकृते वर्तन्ते इत्यर्थः। सम्यक्। एवञ्च सूत्रस्य अर्थः ज्ञातः, वसन्तादिगणे पठिताः शब्दाः ज्ञाताः। अतः तत्र नाम अर्थस्तु ज्ञातव्यः। किमुक्तं तत्र? तदधीते तद्वेद इत्येव। नाम वसन्तादिगणपठितेभ्यः शब्देभ्यः तत्र तदधीते तद्वेद इत्यस्मिन् अर्थे ठक् प्रत्ययः भवति। अणपवादः एषोऽपि, नाम तदेव तत्र औत्सर्गिकः अणप्राप्तः भवति, तस्य अपवादः अयं भवति। सम्यक्।
ततः उदाहरणं साध्यते। मूले उच्यते वासन्तिकः इति। कथयति वसन्तवर्णनपरग्रन्थो वसन्तः, नाम वसन्तस्य वर्णनं यस्मिन् ग्रन्थे कृतं भवति तादृशः ग्रन्थः वसन्तः इत्युच्यते। एवं खलु। अग्रे कथयति तमधीते वेत्ति वा इति। तं वसन्ताख्यं ग्रन्थं यः अधीते अथवा जानाति यः, अर्थात् वेत्ति यः, सः कः? सः वासन्तिकः इति भवति। तत्र वसन्त इत्यस्मात् शब्दात् ठक् प्रत्ययः आदिवृद्धिः, वासन्त ठ ठ इत्यस्य स्थाने इकादेशः भवति, वासन्त इका। ततः भत्वात् तकारोत्तरवर्तीयः अकारः वर्तते, तस्य अकारस्य लोपः भवति। वासन्त इक मेलनेन वासन्तिक, सुप्रत्ययः सस्य ऋत्वविसर्गे सति वासन्तिकः इति प्रयोगः भवति, तत्र सिद्धः। सम्यक्। अग्रिमः तत्र प्रयोगः उक्तः मूले किम्? आथर्वणिकः। तत्र विग्रहः उक्तः किम्? अथर्वाणम् अधीते आथर्वणिकः इति कथयति। तत्र व्याख्यानं करोति। अथर्वणा प्रोक्तः वेदः, एवं खलु। तत्र कश्चन अथर्वा वर्तते, अथर्वर्षिः वा, तेन प्रोक्तः वेदः, नाम तेन तत्र स्वकीये अन्तःकरणे तस्य तद्वेदस्य प्रकाशः जातः, तेन प्रोक्तः वेदः लक्षणया अथर्वा भवति। नाम कश्चन वर्तते अथर्वा, तेन प्रोक्तः वेदः अपि अथर्वा एव। कुतः? उपचारात् अथवा लक्षणया। सम्यक्। तम् इत्यर्थः। नाम तं नाम तम् अथर्वाणम् अधीते वेत्ति वा यः, सः कः? आथर्वणिकः इत्यर्थः। एवं खलु। तत्र कथयति अग्रे, वस्तुतस्तु प्रोक्तप्रत्ययस्य ऋषिभ्यः लुग् वक्तव्यः इति वचनात् लुक् इति। नाम वस्तुतः अत्र एवं स्थितिः वर्तते। लक्षणया इति अथर्वा इत्युक्तं खलु, तथा न। वस्तुतः कथं भाव्यम् इति कथयति व्याख्याता। किं? तेन प्रोक्तम् इत्यस्मिन् अर्थे अत्र प्रत्ययः कर्तव्यः, अण वा अथवा यः कोऽपि वा अर्थः यः तत्र प्राप्तः भवति, सः प्रत्ययः तेन प्रोक्तम् इत्यस्मिन् अर्थे कर्तव्यः, अथर्वन् अण इति। तर्हि तत्र प्रोक्तस्य ऋषिभ्यो लुग् वक्तव्यः इति एकं वार्तिकम् अग्रे आगमिष्यति। नाम ऋषिवाचकेभ्यः शब्देभ्यः प्रोक्तम् इत्यस्मिन् अर्थे विहितस्य प्रत्ययस्य लुग् वक्तव्यः इत्यर्थः। अतः अथर्वणा प्रोक्ता इत्यस्मिन् अर्थे तत्र प्रत्ययः आगमिष्यति, प्रत्ययः आगच्छति, तस्य लुक् च भवति इति। अतः अथर्वा इत्येव अवशिष्यते। अथर्वन् इति शब्दः भवति, तस्य प्रथमाविभक्तेः एकवचने अथर्वा इत्येव भवति इत्यर्थः। एवं खलु। अतः तदेव मूले किमुक्तम्? अथर्वाणम् अधीते इति खलु उक्तम्। तर्हि कथयति तत्र। तर्हि अथर्वाणम् अधीते इत्यस्मिन् अर्थे अथर्वन् इत्यस्मात् शब्दात् कः प्रत्ययः इति चेत् तत्र ठक् प्रत्ययः। केन? वसन्तादिभ्यष्ठक् इति। एवं खलु। अतः अथर्वन् ठक्, अथर्वन् ठ आदिवृद्धिः, इकादेशः आदौ, अथर्वन् इक आदिवृद्धिः, आथर्वन् इक। आथर्वन् इक इत्यवस्थायां नस्तद्धिते इत्यनेन सूत्रेण टिलोपः स्यात्। नाम आथर्वन् इत्यत्र अन् इति यः टिभागः अस्ति तस्य टिभागस्य लोपः स्यात्। परन्तु प्रयोगः अपेक्षितः आथर्वणिकः, तत्र तु टिभागः श्रूयमाणः वर्तते। टिभागस्य यदि लोपः स्यात् तर्हि तु इष्टं रूपं नैव लप्स्यते। अथर्व इक, अथर्विकः इति अनिष्टः प्रयोगः लप्स्यते। अतः तत्र कथयति व्याख्याता अग्रे, आथर्वणिक इत्यत्र नस्तद्धिते इति टिलोपमाशङ्क्याः। नाम नस्तद्धिते इत्यनेन
टिलोपः प्राप्तः भवति, परन्तु नाम टिलोपस्य शङ्कां कुर्वन् कथयति। किं? दाण्डिनायनेति। मूले पश्यन्तु किमुक्तं? दाण्डिनायन इति सूत्रे निपातनात् टिलोपो न इत्यपि वक्तुं शक्नुमः, निपातनान्न टिलोपः इत्यपि वक्तुं शक्नुमः। एवं खलु? अस्माभिः दाण्डिनायन हास्तिनायन इति सूत्रं पठितं गतप्रकरणे। किं तत्र कथं तत् सूत्रं समग्रं? दाण्डिनायन हास्तिनायनाथर्वणिक जैम्हाशिनय वाशिनाय निभ्रौणहत्य दैवत्य सारवैक्षवाक मैत्रेय हिरण्मयानि। एवं खलु तत् सूत्रं? तर्हि तत्र अवधानं कृतं वा? पश्यन्तु, आथर्वणिका इति अस्ति इति शब्दः पठितः तत्र। तस्य रूपसिद्धिः अस्माभिः तत्र कृता आसीत्, एवमेव कृता आसीत्। तेन प्रोक्तम् इत्यादीन् अर्थान् आदाय एव तत्र वयं रूपसिद्धिमपि कृतवन्तः। एवं खलु? तर्हि नाम तत्र सूत्रे दाण्डिनायन इति क्षन्तव्यम्, आथर्वणिक इति शब्दः पठितः। अतः तत्र निपातनात् आथर्वन् इक इत्यवस्थायां नस्तद्धिते इत्यनेन प्राप्तः यः लोपः सः न भवति। अतः का स्थितिः जायते? आथर्वन् इक आथर्वनिक अणत्वं भवति। अट्कुवाङ्नुं व्यवायेऽपि आथर्वणिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति आथर्वणिकः इति प्रयोगः सिद्ध्यति। सम्यक्। अतः अथर्वाणम् अधीते वेत्ति वा आथर्वणिकः इति अस्माभिः साधितं। सम्यक् भवतु। ततः अग्रे कथयति, व्याख्याता किमपि कथयन्नस्ति। यद्यपि मूले तु सूत्रे विचारः सम्पन्नः, व्याख्यात्रा किमपि उच्यते। किमुच्यते तद् द्रक्ष्यामः। वान्तसंयोगपूर्वकत्वात् तु नाल्लोपः इति। नाम आथर्वन् इक इत्यवस्थायां तत्र अल्लोपो नः इत्यनेन सूत्रेण आथर्वन् इत्यत्र यः अन् इति टिभागः अस्ति तस्य अकारस्य लोपः प्राप्तः भवति। परन्तु तस्य एकः निषेधः अपि वर्तते। किं? न संयोगाद्वमन्तात्। वान्तसंयोगपूर्वकत्वात्, वान्तसंयोगपूर्वकत्वं यस्य अकारस्य वर्तते तस्य लोपः न भवति। केन? अल्लोपो नः इति तस्य सूत्रस्य अर्थः। वयम् आथर्वन् इत्यत्र पठन्तः स्मः। अन् इत्यत्र यः अकारः, तस्मात् पूर्वं यः संयोगः सः वान्तः वर्तते। ऋ आथर्वन् ऋ अनयोः द्वयोः व्यञ्जनयोः तत्र संयोगः वर्तते। सः संयोगः वान्तः। वकारः अन्ते वर्तते यस्य संयोगस्य, सः वान्तसंयोगः। अतः न संयोगाद्वमन्तात् इत्यनेन प्रकृते अल्लोपः न भवति। अतः अल्लोपो नः इत्यनेन प्रकृते अल्लोपः अपि न शङ्कनीयः। अतः आथर्वणिकः इत्येव प्रयोगः भवति। सम्यक् इति एतावान् कश्चन विशेषः तत्र वसन्तादिभ्यष्ठक् इत्यस्मिन् सूत्रे वर्तते। अन्यानि रूपाणि अपि तत्र साधयितुं शक्नुमः। ग्रीष्मम् अधीते वेत्ति वा? किं रूपं भविष्यति? ग्रैष्मिकः। वर्षाम् अधीते वेत्ति वा? वार्षिकः। शरदम् अधीते वेत्ति वा? शारदिकः। एवं खलु? हेमन्तम् अधीते वेत्ति वा? हैमन्तिकः। शिशिरं शैशिरिकः। प्रथमम् अधीते वेत्ति वा? प्राथमिकः। अत एव प्राथमिकछात्राः एते इति कथयामः खलु? तत्र एतेन वसन्तादिभ्यश्च इत्यनेन ठक् भवति। तदधीते तद्वेद इत्यस्मिन् अर्थे। गुणम् अधीते वेत्ति वा? गौणिकः। एवं खलु? चरमम् अधीते वेत्ति वा? चारमिकः। अनुगुणम् अधीते वेत्ति वा? आनुगुणिकः। अथर्वन् इत्यस्य रूपं साधितम्। आथर्वण इत्यपि शब्दः अस्ति। अतः आथर्वणम् अधीते वेत्ति वा? आथर्वणिकः। उभयथापि आथर्वणिकशब्दः एव सेत्स्यन्ति। अथर्वन् शब्दं स्वीकुर्याम वा आथर्वण इति शब्दं वा स्वीकुर्याम। एवं किल? एवं तर्हि एवं रीत्या विशिष्टाः एते शब्दाः तत्र अस्मिन् विशिष्टे अर्थे अस्माभिः साध्यमानाः साधिताः च वर्तन्ते। एवं किल? भवतु।
इदानीम् अग्रे महती काचित् यात्रा कर्तव्या अस्ति अस्माभिः। यस्य आचार्यस्य प्रणीताम् अष्टाध्यायीम् अथवा येन आचार्येण प्रणीताम् अष्टाध्यायीं वयं पठन्तः स्मः, यस्य आचार्यस्य पदचिह्नानुगामिनः वयं तच्छिष्याः स्मः, तस्य आचार्यस्य पुण्यनाम यद्वर्तते पाणिनिः इति, तस्य पाणिनिशब्दस्य रूपसिद्धिः इदानीम् अस्माभिः करिष्यते। तत्र पाणिनि इति एकं शब्दम् आदाय महती काचित् शास्त्रीया व्यवस्था पाणिनिशब्दव्याजेन इतोपि अग्रे उक्ता भविष्यति। सम्यक्। अतः तत्रैव कथयति किम्, अथ पाणिनिशब्दं व्युत्पादयितुम् उपक्रमते इति। पाणिनिशब्दस्य व्युत्पादनं कर्तुम् आरभते, उपक्रमते अर्थात् आरभते, आरम्भं करोति इति। तदर्थं तत्र सूत्रं स्वीकरोति। साक्षात् वसन्तादिभ्यष्टक इति सूत्रानन्तरमेव तत्र अष्टाध्याय्यां सूत्रं वर्तते यत् तद् एवं भवति। प्रोक्ता लुक् इति सूत्रस्य पदच्छेदः द्रष्टव्यः। प्रोक्तात् इति पञ्चमी विभक्तेः एकवचनं भवति। सम्यक्। लुक् इति प्रथमा विभक्तेः एकवचनं भवति। समीचीनं। तत्र तदधीते तद्वेद इत्यस्मात् सूत्रात् नाम तत् समग्रं सूत्रमेव अनुवर्तते। तदधीते तद्वेद, ततः तद्धिताः, ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि लभ्यते। सम्यक्। इदानीं व्याख्याता किं कथयति तत् पश्यामः। कथयति प्रोक्तशब्देन प्रोक्तार्थप्रत्ययो विवक्षितः। स च प्रोक्तार्थप्रत्ययाः अग्रे पठिष्यन्ते अस्माभिः। तेन प्रोक्तं चतुर्थाध्यायस्य तृतीयपादस्य 1,100 सूत्रं भवति। तेन प्रोक्तं, ततः आरभ्य तेन प्रोक्तम् इति अधिकारः आरब्धः भवति। तत्र प्रोक्तार्थाः प्रत्ययाः तत्र पठिष्यन्ते। सम्यक्। अतः तत्र उच्यते प्रोक्तशब्देन प्रोक्तार्थप्रत्ययो विवक्षितः। सम्यक् भवतु। तर्हि प्रोक्तार्थप्रत्ययान्तात् इत्यर्थः अवगन्तव्यः। कुतः? प्रत्ययग्रहणे तदन्ताः ग्राह्याः। अतः न अयं विषयः व्याख्यात्रा न उक्तः, मया मम अवगमनाय अथवा भवतां स्पष्टीकरणाय उच्यमानं वर्तते इति। एवं खलु? अस्तु, अग्रे किमुच्यते? अध्येतृवेदितृप्रत्ययस्य इति प्रकृतत्वात् लभ्यते इति। अध्येतृप्रत्ययः नाम तदधीते इत्यस्मिन् अर्थे यः प्रत्ययः, सः अर्थः अध्येतृप्रत्ययः। तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः विधीयते, केन? प्रकृतेव प्रकरणे। सः प्रत्ययः वेदितृप्रत्ययः। किमपि नास्ति, तदधीते तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः, सः प्रत्ययः अध्येतृवेदितृप्रत्ययः भवति इत्यर्थः। कथयति अध्येतृवेदितृप्रत्ययस्य इति प्रकृतत्वात् लभ्यते, नाम प्रकृतप्रकरणे। प्रोक्ताल्लुक् इति सूत्रं पठितं, प्रकृतप्रकरणञ्च कस्य अर्थस्य प्रवर्तते? तदधीते तद्वेद इति अर्थस्य प्रकृतप्रकरणं वर्तते, अथवा इति अर्थयुक्तं प्रकृतप्रकरणं वर्तते इत्यर्थः। सम्यक्। ततः अग्रे कथयति तदाह प्रोक्तार्थकेति, नाम सूत्रार्थं पश्यन्तु किम् उक्तवान् मूले। प्रोक्तार्थकप्रत्ययात् परस्य अध्येतृवेदितृप्रत्ययस्य लुक् स्यात्। नाम प्रकृते तादृशः शब्दः आदौ अपेक्षितः यः शब्दः प्रोक्तार्थप्रत्ययान्तः स्यात्। नाम प्रोक्तार्थे यः प्रत्ययः विहितः सः प्रत्ययः यस्य अन्ते भवति, तादृशः शब्दः अपेक्षितः। सम्यक्। तस्मात् नाम तदन्तात् अपि तत्र
अध्येतृवेदितृप्रत्ययः यदि उक्तः वर्तते नाम तदधीते तद्वेद इत्यस्मिन् अधिकारे अथवा इत्यस्मिन् अर्थे यः प्रत्ययः उक्तः सः प्रत्ययः यदि तस्मात् विहितः वर्तते तर्हि तादृशस्य अध्येतृवेदितृप्रत्ययस्य लुक् स्यात् नाम लुक् भवति इत्यर्थः। इति कस्य अर्थः? प्रोक्ता लुकु इत्यस्य अर्थः। सम्यक्। पणनं पण इति इदानीम् आरभ्यते पाणिनिशब्दस्य व्युत्पत्तिः मूलादारभ्यते। पणनं पणः इत्युच्यते। नाम पणनं पणः भवति। तर्हि पणः को अर्थः कथयति व्याख्याता कथयति स्तुतिरित्यर्थः। पणः स्तुतिः इति भवति। सम्यक्। ननु अग्रे गति ननु हलश्च इति घञ् उपधावृद्धिः स्यात् इति। नाम पणनं पणः इति तत्र घञ् प्रत्ययः यदि उक्तः भावे वा अथवा यस्मिन् अर्थे घञ् प्रत्ययः उच्यते तस्मिन् अर्थे वा प्रकृते सङ्गतेः अनुसारं घञ् प्रत्ययः यदि अपेक्षिते अर्थे उच्येत तर्हि पणशब्दात् घञ् सति घञः अवशिष्यते सत्यं, परन्तु हलश्च इत्यनेन सूत्रेण उपधावृद्धिः खलु स्यात्। पण नाम पण इति धातुः कश्चन, तस्मात् धातोः घञ् सति पणशब्दः यदि साधनीयः कः सः हलश्च इत्यनेन विहितः यः घञ् प्रत्ययः सः कः? सः कृतप्रत्ययः, न तु तद्धितप्रत्ययः। नाम पणः इति साधनीयः तर्हि तत्र कश्चन धातुः वा कश्चन धातोः कश्चन प्रत्ययः खलु चिन्तनीयः, कल्पनीयः अथवा पठनीयः खलु। तर्हि पणशब्दात् यदि घञ् प्रत्ययः कृतः तर्हि घञ् तु ञित् यदा परतः भवति तर्हि अतोपधायाः इत्यनेन पणधातोः उपधायाः वृद्धिः क्रियेत। वृद्धौ सत्यां पण इति शब्दः न सिद्ध्येत। पण अर्थात् घञ् पण पण इति शब्दः न सिद्ध्येत, परन्तु पाण इति शब्दः सिद्ध्येत्। तर्हि तत्र कथयति नाम इति आशङ्क्याः वस्तु इत्यतः आह नाम अतः कथयति किं घञर्थे इति पणीति मूले पश्यन्तु घञर्थे कविधानं नाम घञर्थे कविधानमपि क्वचित् वर्तते नाम कप्रत्ययस्यापि विधानं क्वचित् वर्तते। एतं नियमं तु वयम् अग्रे कृदन्तेषु पठिष्यामः। घञर्थे कविधानं नाम घञर्थे कप्रत्ययस्यापि विधानं भवति इति केभ्यः भवति कदा भवति तत्सर्वं कृदन्तेषु पठिष्यते। अतः प्रकृते घञ् न भवति, परन्तु घञर्थे कप्रत्ययस्य विधानं भवति इत्यर्थः। कथयति इति कः? अतः पणशब्दात् प्रकृते घञ् न परन्तु कप्रत्ययः भवति। अतः पणधातोः इत्यर्थः। पणधातोः कप्रत्ययः भवति। अतः पण ककारस्य अकारः अवशिष्यते। प्रकृते वृद्ध्यादिकं कर्तुं किमपि निमित्तं नास्ति। अतः पण इति तत्र शब्दः प्रातिपदिकं सिद्धं भवति। अतः तत्र पणः इति रूपं सिद्धं भवति। अपि च प्रकृते स्तुतिः इति अर्थः कुतः स्वीकृतः पणशब्दस्य इति चेत् तत्र पणव्यवहारे स्तुतौ इति कश्चन धातुः भवति। तस्य अकारस्य इतसंज्ञा अनुनासिकत्वात् इतसंज्ञया पण इति अवशिष्यते। तस्मात् अयं कप्रत्ययः घञं प्रबाध्य अतः पण इति रूपं सिद्धं भवति। अतः उक्तं तत्र पणनं पणः। पणनम् इति तु ल्युडन्तः प्रयोगः। पणनं पणः अनयोः समानः अर्थः, परन्तु अर्थस्पष्टतायै अत्र एवं रीत्या उक्तं। सम्यक्। अतः पणः शब्दः आदौ सम्यक्तया साधनीयः। कृदन्तः एषः शब्दः पणधातोः कप्रत्यये कृते सिद्ध्यति। पणशब्दः यस्य च अर्थः कः? स्तुतिः। पणः अर्थात् स्तुतिः। सम्यक् इति। ततः कथयति पणीति मूले उक्तं खलु सोऽस्यास्ति पणी इति। नाम पणः अस्य अस्ति नाम
यस्य पणः वर्तते सः पणी भवति। कुतः कथयति? अत इनीठनौ इति मत्वर्थे इनिः इति। अत इनीठनौ इत्यनेन पणशब्दात् मत्वर्थे सः अस्य अस्ति अथवा अस्मिन् अस्ति इत्यस्मिन् अर्थे तत्र इनि प्रत्ययः भवति। पण इनि, इनि इत्यस्य इन् अवशिष्यते। पण इन्। पण इत्यत्र णकारोत्तरवर्ती यः अकारः तस्य लोपः भवति। पण इन्, पणिन् इति मूलशब्दः सिद्धः भवति। तस्य प्रथमाविभक्तेः एकवचने पुल्लिङ्गे पणी इति रूपं भवति। सम्यक्। अतः प्रकृते पणि इति शब्दः सद्यः सिद्धः। इतः अग्रे पाणिनिशब्दं प्रति गन्तव्यमस्ति मन्दं मन्दं। तां सर्वां प्रक्रियां वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे तावत् एतावानेव विशेषः भवतु। अतः वयम् अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च रक्ताद्यर्थकप्रकरणस्यास्य 12 पाठः एषः सम्पन्नतां गतः।